तृतीय अध्याय एकम पाठ्यक्रमे संस्कृतस्य स्थानम्। क आधुनिक भारते सामान्य विद्यालय व्यवस्थायां विविध प्राथमिक माध्यमिक उच्च माध्यमिक स्तरेषु संस्कृतस्य स्थानम्। एकम वाण्यिकासमलङ्करोते पुरुषं या संस्कृताधार्यते इत्यादिभिवचोभिज्ञायते यत् संस्कृतभाषायाः महत्त्वमद्वितीयमिति। संस्कृतस्य स्थानं वर्तमानशिक्षाप्रणाल्यां पाठ्यक्रमे वा कीदृशमिति विषयं विचारणीयः। एकं प्राथमिकस्तरेषु संस्कृतस्य स्थानम्। आधुनिकप्राथमिकस्तरेषु संस्कृतस्य शिक्षणं मातृभाषायां क्षेत्रीयभाषायां च भवति। अस्मिन् स्तरे संस्कृतमवश्यमेव पाठयितव्यम् इति संस्कृतज्ञः स्वीकुर्वन्ति। संस्कृत आयोग 1956-57 1956 1957 एतदुपरि बलं प्रदत्तं यत् विद्यालयेषु संस्कृतशिक्षणम् अनिवार्यरूपेण कर्तव्यम्। पाठ्यसहगामिक्रियासु संस्कृतशिक्षायाः प्रभावः अवश्यमेव स्थापनीयः येन छात्राणां नैतिकमूल्यानां विकासः स्यात्। यथा एकं प्रातःकालीनप्रार्थनायां संस्कृतश्लोकानां मन्त्राणां च उच्चारणं कर्तव्यम्। द्वे संस्कृतभाषायां लघुकथाः श्रावणीयाः। त्रीणि शुद्धोच्चारणस्य हेतोः लयसहित श्लोकानां गानं व्यक्तिगतं सामूहिकं च कारयितव्यम्। चत्वारि शब्दभण्डारवृद्धिकरणम्। पञ्च मातृभाषायां पुस्तकस्थतत्त्वानि उपदेष्टव्यानि। षट् सरलसुबोधश्लोकानां कण्ठस्थीकर्तव्यः। सप्त पाठस्थाः कतिपयशब्दरूपाणि च स्मारयितव्यानि। अष्ट अभ्यासमाध्यमेन व्याकरणनियमान् पाठितव्यः। नव व्यवहारेषु समागतायोः पशुपक्षिणोः फलशकयोश्च तदन्यवस्तूनां च सचित्रं नाम संस्कृतेन उपदेष्टव्यम्। द्वे माध्यमिकस्तरेषु संस्कृतस्य स्थानम्। अधुना प्रायः 10वीं कक्षापर्यन्तमेव संस्कृतं सर्वेषु विद्यालयेषु अनिवार्यः वर्तते। माध्यमिकशिक्षायाः स्तरस्योन्नयनाय निर्मितेन आयोगेन द्विभाषासूत्रं प्रस्तुतम्। अस्य सूत्रस्य द्वयोः विकल्पयोः शास्त्रीयभाषायाः अपि स्थानम् आसीत्। वैकल्पिकरूपेण क्षेत्रीयभाषायाः स्थाने संस्कृतस्य स्थानं राज्यसर्वकाराणामनुशंसातः पाठ्यते। केन्द्रीयमाध्यमिकशिक्षा परिषदा एवं परामर्शदातृ समित्या 1988 1988 संबद्धेषु विद्यालयेषु संस्कृतभाषा षष्ठकक्ष्यातः अष्टमकक्ष्यापर्यन्तं तृतीयभाषात्वेन नवम-दशमकक्षयोश्च सा द्वितीयभाषात्वेन पाठ्यते स्म। तृतीयभाषात्वेन काः भाषाः पाठनीया इति विचारप्रसङ्गे संविधानस्य 8वी अनुसूची आश्रिता। संविधानस्य 8मानुसूच्यां स्वीकृतासु भाषासु केवलं संस्कृतं त्रिभाषासूत्रसूचितः। तेन कारणेन संस्कृतं वैकल्पिकविषयत्वेन पाठ्यते। राममूर्ति आयोगेनापि 1990 1990 शास्त्रीयभाषायाः अध्ययनाध्यापनोपरि महत्त्वं प्रदत्तम्। संस्कृतस्य विधिवत् शिक्षणस्य संरक्षणस्य संवर्धनस्य च विकासाय प्रयासानाम् आवश्यकता अस्ति। त्रीणि उच्चमाध्यमिकस्तरेषु संस्कृतस्य स्थानम्। अस्मिन् स्तरे संस्कृतभाषायाः वैकल्पिकरूपेण स्थानं वर्तते। उच्चमाध्यमिकस्तरे वैकल्पिकविषयचयनप्रक्रिया कारणात् संस्कृतमिदं वैकल्पिकविषयरूपेण पाठ्यते। राममूर्ति आयोगेन 1990 तमे वर्षे शास्त्रीयभाषायाः अध्ययन-अध्यापनोपरि महत्त्वं प्रदत्तम्। ते अपि स्वीकुर्वन्ति यत् भारतीयसंस्कृतेः संरक्षणाय संवर्धनाय च पाठ्यक्रमेषु संस्कृतस्य स्थानम् अवश्यमेव प्रदातव्यम्। विश्वविद्यालय आयोगः राधाकृष्णन आयोगः 1948 39 1948 1949 अन्तरस्नातक पाठ्यक्रमे संस्कृतस्य स्थानम् अवश्यमेव भविष्यति। यतो हि संस्कृतभाषा साहित्यञ्च अस्माकं सांस्कृतिकोत्तराधिकारः अस्ति, यस्मिन् साहित्ये अनुसन्धानस्य विस्तृतं क्षेत्रमस्ति। यथा एकम् उच्चमाध्यमिकस्तरे संस्कृतम् अनिवार्यरूपेण वैकल्पिकरूपेण च निर्धारयितुं शक्यते। द्वे साहित्यं प्रति संवेदनशीला अभिरुचिकरणम्। त्रीणि छात्राणां मनसि संस्कृतं प्रति भावाभिव्यक्तिः भवितुं शक्यते। चत्वारि अन्वेषणकार्येषु दक्षतोत्पादनम्। पञ्च चतुर्विधिकौशलेषु दक्षतोत्पादनम्। ख परम्परागत संस्कृत पाठशालायां संस्कृतस्य स्थानम्। द्वे अमृतं मधुरं सम्यक् संस्कृतं हि ततो अधिकम्। देवभोग्यमिदं यस्मात् देवभाषेति कीर्त्यते। पुरा संस्कृतभाषा व्यवहारभाषा साहित्यिकभाषा च आसीत्। अद्यतनेषु दिनेषु संस्कृतभाषायाः व्यवहारे विना समाजे कार्य सिद्धते। संस्कृतायोगस्य प्रतिवेदने अपि उल्लिखितं वर्तते यत् भारतीयसभ्यता वैदिककालादारभ्य 400 वर्षाणि यावत् संस्कृतभाषयैव स्वाभिव्यक्तिं प्रदर्शितवती।
भारते भाषमाणाः सर्वेः भाषाः संस्कृतरूपीवृक्षस्य लताः सन्तीति कथने नास्ति लेशः अपि सन्देहः। संस्कृतभाषाविषये संस्कृतायोगेन याः संस्तुतयः कृताः ताः महत्त्वपूर्णाः। सम्प्रति सम्पूर्णदेशे प्राच्य प्राथमिक माध्यमिक विद्यालयेषु संस्कृतमहाविद्यालयेषु विश्वविद्यालयेषु संस्कृतसंस्थानादिषु च अनिवार्यतया प्रधानभाषारूपेण संस्कृतशास्त्रशिक्षणं भवति। अस्माकं देशे बहवः संस्कृतविद्वांसः पण्डिताः छात्राः पुरोहिताः सन्ति। एते प्रतिदिनं संस्कृतभाषामाध्यमेन पाठयन्ते, पूजां च कुर्वन्ति। गर्भाधानादारभ्य अन्त्येष्टिक्रियापर्यन्तं मानवस्य ये वैदिककार्यकलापाः भवन्ति ते संस्कृतभाषामाध्यमेनैव प्रचलन्ति। संस्कृतः अनेकभारतीय आर्यभाषाणां जननी अस्ति। इदानीं दैनिकजीवने परम्परागत संस्कृत पाठशालायां संस्कृतस्य स्थानं प्रमुखतया वर्तते। संस्कृतस्य स्थाननिर्धारणे विभिन्न आयोगस्य क्रमिक संक्षिप्त प्रतिवेदनम्। 1. राधाकृष्ण आयोगः 1948 39 1948 1949 विश्वविद्यालय आयोगः। संस्कृतभाषायाः कृते समुचितं स्थानं स्यात्। 2. माध्यमिक शिक्षा आयोगः मुदालियरायोगः 1952 53 1952 1953 विद्यालयानां पाठ्यक्रमे संस्कृतभाषापि संयोज्या। 3. संस्कृतायोगः 1956 57 1965 1957 भारतसर्वकारेण सुनीतिकुमारचटर्जी महोदयस्य अध्यक्षतायाम् 11 सदस्यीयः संस्कृतायोगः नियुक्तः। संस्कृतभाषा संरक्षणाय संवर्धनाय विकासाय च प्रतिवेदितः आयोगः 1957 1957 तमे वर्षे। 4. संस्कृतायोगस्य प्रतिवेदनमनुसृत्य वाराणस्याम् 1958 1958 तमे वर्षे सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य स्थापना अभूत्। 5. शिक्षायोगः कोठारी आयोगः 1964 66 1964 1966 1964 1964 ख्रीष्टाब्दे जुलाई मासे 14 दिनाङ्के विश्वविद्यालयानुदानायोगस्य प्रधानाचार्यस्य प्रो डी. एस्. कोठारी महाभागस्य अध्यक्षतायां शिक्षायोगस्य नियुक्तिः अभवत्। आयोगः संस्कृतशास्त्रशिक्षणस्य महत्त्वं स्वीकृत्य राष्ट्रियशिक्षाप्रणाल्यां संस्कृतं विशिष्टं स्थानं धारयति इत्युक्तवान्। 6. राष्ट्रियशिक्षानीत्यां संस्कृतस्य स्थानं 1968 1968 ख्रीष्टाब्दे नवशिक्षानीतौ 1986 1968 ख्रीष्टाब्दस्य राष्ट्रियशिक्षानीत्या प्रावधानानि आवर्तितानि। ते यथा 1. विश्वविद्यालयस्तरे तत्त्वाध्ययनस्य संस्कृतस्य अध्ययनम् अनुसन्धानं च कारयितव्यम्। 2. संस्कृतग्रन्थानाम् अन्यभाषासु अनुवादः कारणीयः। 3. भारते संस्कृत पाली प्राकृत अन्यशास्त्रीयभाषासु च सम्बन्धः योजनीयः। 4. 1986 1968 तमे वर्षे राष्ट्रियशिक्षानीतेः विभिन्नेषु विषयेषु गवेषणाकार्यार्थं संस्कृतस्य स्थानं प्रदत्तम्। 5. 14 अक्टूबर 1978 14 अक्टूबर 1978 तमे वर्षे राष्ट्रियसंस्कृतशिक्षासम्मेलने उद्घाटनभाषणे उपराष्ट्रपति वि. डी. जतिमहोदयेन संस्कृतस्य महत्त्वविषये उक्तं यत् संस्कृतं भारते पुरातनविचाराणां संवाहिका शैक्षणिक सांस्कृतिक परम्पराणां संरक्षिका अस्ति। 6. 1988 1988 ईस्वी वर्षे मार्चमासे संस्कृतस्य स्थानं प्रदत्तः। संस्कृतेन सह क्लासिकल इति शब्दं संयोज्य त्रिभाषासूत्रसूचितः। 7. 1999 1989 मार्चमासस्य 17 दिवसे 17 1989 सर्वोच्चन्यायालयः संस्कृतस्य उचितं स्थानं प्रदत्तः। 8. राममूर्ति आयोग 1990 1990 शास्त्रीयभाषायाः अध्ययन अध्यापनोपरि महत्त्वं प्रदत्तम्। वर्तमानकाले अपि संस्कृतस्य विविध पाठ्यक्रमाः सम्यग्रूपेण प्रचलन्ते। त्रिभाषासूत्रेषु संस्कृतस्थस्थानम्। 4. त्रिभाषासूत्रान्तर्गते विद्यालयेषु त्रीणां भाषाणां शिक्षणम् अनिवार्यं स्वीकृतम्। 3 भाषासु मातृभाषा अथवा क्षेत्रीयभाषा 2. हिन्दी 3 आङ्ग्लभाषा च सन्ति। सर्वैः राज्यैः इमं सिद्धान्तं स्वीकृतम्। उत्तरभारतस्य हिन्दीभाषी प्रान्तेषु तृतीया भाषारूपे संस्कृतभाषायाः अध्ययनं प्रचलने अभवत्। केन्द्रीयविद्यालयेषु अपि कक्षा 6तः 8मी कक्षा तावत् संस्कृतम् अनिवार्यरूपेण स्वीकृतम्। 9मी कक्षातः 10मी कक्षा तावत् ऐच्छिकविषयरूपेण च स्वीकृतम्।
1988 तमे वर्षे केन्द्रीय शिक्षा सलाहकार बोर्ड संस्कृते कुठाराघातः कृतवान्। अनेन अनुशंसा कृतं यत् त्रिभाषासूत्रान्तर्गतं संस्कृतस्य शिक्षणं न भवेत्, अर्थात् स्वतन्त्रविषयरूपे संस्कृतस्य शिक्षणं समाप्तं भवेत्। संस्कृतं हिन्दी इत्यनेन सह संगठितं भवेत्। हिन्दीभाषाप्रदेशेषु हिन्दीभाषया सह संस्कृतं योजने 20% अङ्काः निश्चिताः स्युः। अनेन नियमानुसारेण संस्कृतशिक्षणं हिन्दीभाषौ प्रदेशेषु हिन्दीविषयेन सह केवलं 20% भारस्य एव आसीत्। संशोधितत्रिभाषासूत्रे संस्कृतस्य स्थितिः। 1. प्राथमिकविद्यालयस्तरः कक्षा प्रथमातः पञ्चमी पर्यन्तं सामान्यविद्यालयेषु संस्कृतशिक्षणं न भवति। संस्कृतं प्राथमिकविद्यालयेषु कक्षा तृतीयतः एकस्मिन् विषयरूपे च संस्कृतस्य प्रावधानम् अस्ति। 2. उच्चप्राथमिकः स्तरः कक्षा षष्ठीतः अष्टमी पर्यन्तं सामान्यशिक्षायाः विद्यालयेषु तृतीयाभाषारूपेण सरलसंस्कृतस्य शिक्षणं भवति। संस्कृतविद्यालयेषु च संस्कृतस्य अध्ययनम् एकस्मिन् प्रमुखविषयरूपे भवति। 3. माध्यमिकः स्तरः कक्षानवमीतः दशमी पर्यन्तं सामान्यशिक्षणस्य विद्यालयेषु संस्कृतस्य तृतीयाभाषारूपे अध्ययनं प्रचलति। संस्कृतविद्यालयेषु च द्वितीया भाषारूपे प्रमुखा भाषारूपे संस्कृतस्य अध्ययनं प्रचलति। 4. उच्चमाध्यमिकस्तरः केन्द्रीयशिक्षाबोर्ड संस्कृतस्य वैकल्पिकविषयरूपे प्रचलति। वैकल्पिकविषयरूपे स्वतन्त्रविषयरूपे प्रचलति। प्रादेशिकसर्वकार अपि उच्चमाध्यमिकस्तरे संस्कृताध्ययनं न संस्कृतशिक्षायोगः पाठ्यक्रमः त्रिभाषासूत्रम् एवं तेषामुद्देश्यानि च। 5. क संस्कृतायोगः 1956 1965 1957 जनतायाः लोकसभायाश्च अनुरोधे केन्द्रीयसर्वकारेण अक्टूबर मासस्य प्रथमदिनाङ्के 1956 1965 तमे वर्षे संस्कृत आयोगः संघटितः। भारतस्य सुप्रसिद्धशिक्षाविदः स्व डॉ. सुनीतिकुमार चटर्जी महोदयस्य अध्यक्षतायां 9 सदस्यात्मकः आयोगः निर्धारितः। संस्कृतस्य दिव्यता विकासाय संवर्धनाय भारतीयसंस्कृतेः संरक्षणाय प्राचीनसंस्कृतशास्त्रसंरक्षणाय भारतीयभाषा संवर्धनाय संस्कृत आयोगः 1956 1965 5 गठनस्योद्देश्यानि निर्धारिताः। अस्य आयोगस्य विद्वद्भिः सम्पूर्णदेशे प्रचलितायाः पारम्परिक्याः आधुनिक्याश्चेति द्विविधायाः अपि संस्कृतशिक्षायाः प्रत्यक्षज्ञानं प्राप्तं तथा च साक्ष्याणि स्वप्रश्नावल्याश्चोत्तराणि स्वपरिपक्वज्ञानानुभवविचारैः समन्वयद्भिः तैः अक्टूबर मासे 1957 तमे वर्षे स्वीयं सम्पूर्णप्रतिवेदनं प्रस्तुतम्। 12 अस्मिन् प्रतिवेदने समानितसदस्यैः संस्कृतशिक्षायाः संवर्धनार्थं समतयः प्रदत्ताः। यस्य प्रतिवेदनस्य प्रकाशनम् उत्तरप्रदेश संस्कृत अकादमी प्रकाशकः सम्पूर्णानन्द संस्कृतविश्वविद्यालय वाराणसी 1989 1979 प्रथमसंस्करणं द्रष्टव्यम्। 3. संस्कृतपाठ्यक्रमस्य प्रकाराः। संस्कृताध्ययनस्य दृष्ट्या भारतवर्षे प्रायशः द्वयोः पाठ्यक्रमयोः व्यवस्था अस्ति। 1. शास्त्रीयविद्यालय महाविद्यालयेषु च प्रथमा प्रवेशिका मध्यमा उपाध्यायः शास्त्री स्नातकः प्रविधिः पाठ्यक्रमः यः साहित्ये व्याकरणे दर्शने आयुर्वेदे ज्योतिषे धर्मशास्त्रे आचार्यः इति उपाधिं प्रददाति तान् पाठ्यक्रमे अवश्यः सम्मिलितः भवेत्। विशिष्टदक्षता प्राप्त्यर्थं प्रवीणता प्राप्त्यर्थं च अनुसन्धानकार्येषु विशेषावधानस्य आवश्यकता अस्ति। विद्यावारिधि PhD इति विद्यावाचस्पते D.Litt इत्यादि उपाधीनां प्राप्त्यर्थं छात्रेभ्यः आर्थिकसहायता उपलब्धं भवेत्। 2. आधुनिकविद्यालय महाविद्यालयेषु च षष्ठकक्षातः संस्कृतस्याध्ययनं मातृभाषायां क्षेत्रीयभाषायां च भवति।